अच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तो गोविन्दमादिपुरुषं तमहं भजामि पन्थास्तु कोटिशतवत्सरसम्प्रगम्यो वायोरथापि मनसो मुनिपुङ्गवानां सोऽप्यस्ति यत्र पदसिंहविचिन्ततत्त्वे गोविन्दमादिपुरुषं तमहं भजामि एकोऽप्यसौ रचयितुं जगदण्डकोटि यच्छक्तिरस्ति जगदण्डचयायतन्त अनन्तरस्थपरमाणुचयन्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि यद्भावभावितधियो मनुजस्तथैव सम्प्राप्य रूपमहिमा सनयानभूषः सुखैर्यमेव निगमा प्रतितैस्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसप्रतिभाविताभिस्ताभिर्य एव निजरूपतया कलाभिः गोलोक एव निवसत्य किलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि प्रेमाञ्जनक्षुरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्य गुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि रामादिसूक्तिसुकलानियमेन तिष्ठन् नानावतारमकरोद्भुवनेषु किन्तु कृष्णः स्वयं समभवत् परमः पुमान्यो गोविन्दमादिपुरुषं तमहं भजामि यस्य प्रभा प्रभवतो जगदण्डकोटि कोटिष्वशेषवसुधादिविभूतिभिन्नं तद्ब्रह्म निष्कलमनन्तमशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि माया हि यस्य जगदण्डस्थानि सूते त्रैगुण्यतद्विषयवेदविदायमाना सत्त्वाबलं विपरसत्त्वविशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसत्मतया मनसु यत्प्राणिनां प्रतिफलं स्मरतामुपेत्य लीलायितेन भुवनानि जयत्रजस्रं गोविन्दमादिपुरुषं तमहं भजामि गोलोकनाम्नि निजधाम्नि तले तस्य देवी महेश हरिधाम सुतेषु तेषु एते प्रभावनिचया विहिताश्च येन गोविन्दमादिपुरुषं तमहं भजामि सृष्टे स्थिते प्रलयसाधनशक्तिरेका सा एव यस्य भुवनानि बिभर्ति दुर्गा इच्छानुरूपमपि यस्य च चेष्टते सा गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यथा दरिविकारविशेषयोगात् सञ्जायते न हि ततः पृथगस्ति हेतोः यः संवृतामपि तथा समुपैति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि दीपाचिरेव हि दशन्तरमभ्युपेत्य दीपायते विवृतहेतुसमानधर्म यस्तादृगेव हि च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि यः कारणार्णवचले भजति स्म योगं निद्रामनन्दजगदण्डसरोमकूपम् आधारशक्तिमवलम्ब्य परां स्वमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि यस्यैकनिश्चितकालमथावलम्ब्य जीवन्ति लोमविलजा जगदण्डनाथ विष्णुर्महंस इह यस्य कलाविशेषु गोविन्दमादिपुरुषं तमहं भजामि भास्वान्यस्मसकलेषु निजेषु तेज सूयं प्रियप्रकटयत्यपि तत्प्रदत्र ब्रह्माय एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं भजामि यत्पादपल्लवयुगं विनिधाय कुम्भ वन्दे प्रणाम समये स गणाधिराज विघ्नान् विहन्तु मलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि
अग्निर्मही गगनमम्बुमरुदिशश्च कालस्तथात्ममनसीति जगत्त्रयाणि यस्मात् भवन्ति विभवन्ति विशन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि यच्चक्षुरे सविता सकलाग्रहाणां राजा समस्तसुरमूर्तिरशेष तेजाः यस्य ज्ञया भ्रमति संहृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि धर्मोऽधपापनिचयश्रुतयास्त्रपांसि ब्रह्मादिकीटपथगावदयश्च जीवा यत्र मत्र विभवा प्रकटप्रभावा गोविन्दमादिपुरुषं तमहं भजामि यस्त्वेन्द्रगोपमथवेन्द्रमहोस्वकर्म बन्धानुरूपफलभाजनमापनोति कर्माणि निर्दहति किन्तु च भक्तिभाजां गोविन्दमादिपुरुषं तमहं भजामि यं क्रोधकामसहजा प्रणयादिभीति वात्सल्यमोहगुरुगौरवसेव्यभावै संचिन्त्य तस्य सदृशं तनुमापुरेति गोविन्दमादिपुरुषं तमहं भजामि श्रियकान्ता कान्ता परमपुरुषा कल्पतरभो ध्रुवा भूमिश्चिन्तामणिगणमयी तोयममृतम् कथागानं नाट्यं गगनमपि वंशी प्रियसखी चिरानन्दं ज्योति तदस्वाद्यमपि च स यत्र क्षीरापि स्रवति सुरभिर्यश्च सुमहान् निमेषादाख्यो वा व्रजति नहि यत्रापि समया भजे श्वेतद्वीपं तमहमिह गोलोकमितियम् विदन्तस्ते सन्तक्षितिविरलचाराः कतिपये ईश्वरा परमा कृष्ण सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्द सर्वकारणकारणम् गोविन्दमादिपुरुषं तमहं भजामि हरे कृष्णा कृष्ण कृष्ण हरे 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 राम राम राम